महाभारतम् यक्षप्रश्नः। पाण्डवानां वनवासविधिः समाप्तप्रायः आसीत्। इन्द्रः पाण्डवानां साहाय्यं कर्तुम् इच्छन् निश्चितवान् यत् कर्णस्य समीपं गत्वा कवचः कुण्डलं च याचनीयम् इति। एषः विषयः सूर्येण ज्ञातः। अथ एकदा उषःकाले सूर्यः कर्णस्य स्वप्ने प्रत्यक्षीभूय उक्तवान्, कर्ण, ब्राह्मणः कश्चित् आगत्य यद्यत् याचति तत्सर्वं ददाति भवान् सर्वदा। भवतः एतं स्वभावं जानन् इन्द्रः ब्राह्मणवेषेण आगत्य कवचं कुण्डलयुगलं च याचति। किन्तु भवता कवचः कुण्डलयुगलं च न दातव्यम्। अन्यत् किमपि अमूल्यं कामं ददातु भवान्। यावत् कवचः कुण्डलयुगलं च भवत्समीपे तिष्ठति तावत् कोऽपि भवन्तं युद्धे जेतुं न अर्हति। तयोः अभावे तु भवतः मरणं सम्भवेत् एव इति। भगवन्, भवान् अत्र आगत्य मां जागरितवान् यत् तदर्थम् अहं कृतज्ञः अस्मि। ब्राह्मणः यत् याचति तत् दातव्यम् इति तु मम व्रतम्। तस्मात् एव कारणात् मया कीर्तिः प्राप्ता अस्ति लोके। एवं स्थिते देवेन्द्रः एव कवचं कुण्डलयुगलं च यदा याचति तदा अहं कथं वा न दद्याम्। अहं तदुभयम् अवश्यं दास्यामि। एतस्मात् मम कीर्तिः वर्धिष्यते, पाण्डवानाम् अपकीर्तिश्च भविष्यति। अपख्यातिप्राप्तिपूर्वकं जीवनेन किं वा प्रयोजनम् इति उक्तवान् कर्णः। मूर्ख, शरीरविनाशिन्याः कीर्तेः प्राप्त्या किं वा प्रयोजनम्। भवतः अर्जुनस्य च युद्धं तु भविष्यति एव। यावत् भवत्समीपे कवचः भविष्यति तावत् इन्द्रसाहाय्येन अपि अर्जुनः भवन्तं जेतुं न अर्हति। अतः इन्द्राय कवचकुण्डलयोः दानं सर्वथा मास्तु इति उक्तवान् सूर्यः। देव, क्षन्तव्यः अहम्। ब्राह्मणः यदा प्रार्थयते तदा अहं प्राणान् अपि दातुं सिद्धः। एवं स्थिते का कथा कवचकुण्डलयोः? एतेषाम् अभावे अपि अहम् अर्जुनं जेतुं शक्ष्यामि एव। परशुरामेण द्रोणेन च दत्तानि अस्त्राणि सन्ति मत्सकाशे इति उक्तवान् कर्णः। तदा सूर्यः उक्तवान्, मया यत् वक्तव्यम् आसीत् तत् उक्तवान् अस्मि। अन्तिमनिर्णयः तु भवतः एव। कवचस्य कुण्डलयोः च दानं यदि निश्चितम् एव तर्हि इन्द्रं दिव्यशक्तिं वा याचतु। सा च इन्द्रशक्तिः प्रबलम् अपि शत्रुं नाशयितुं समर्था। सा शक्तिः अस्ति चेत् भवान् कवचस्य कुण्डलयोः च अभावे अपि अर्जुनं जेतुं शक्नुयात् इति। अत्रान्तरे कर्णेन जागरणं प्राप्तम्। अन्धकारः अपगच्छन् आसीत्। इन्द्रस्य आगमनं प्रतीक्षमाणः एव कर्णः शय्यातः उत्थितवान्। प्रतिदिनं मध्याह्ने कर्णः सूर्योपासनायाः अनन्तरं ब्राह्मणेभ्यः दानं करोति स्म। तत्समये इन्द्रः ब्राह्मणवेषेण कर्णसमीपम् आगत्य भिक्षां देहि इति याचितवान्। कर्णः तम् अपि आदरेण सत्कृत्य, ब्राह्मणोत्तम, किम् अपेक्षते भवान्? सुन्दर्यः स्त्रियः, फलवती भूमिः उत श्रेष्ठाः धेनवः, किं दातव्यं मया इति पृष्टवान्। वत्स, तादृशं किमपि न आवश्यकं मम। भवतः कवचं कुण्डलयुगलं च अहम् अपेक्षे इति उक्तवान् इन्द्रः। ब्राह्मणोत्तम, कवचः कुण्डलयुगलं च मम शरीरस्य अङ्गभूते, ते मम प्राणायेते। अतः ताभ्यामृते अन्यत् किमपि प्रार्थयतु भवान् इति निवेदितवान् कर्णः। मम तु कवचः कुण्डले चैव आवश्यके, न अन्यत् किमपि
इति उक्तवान् इन्द्रः। तदा कर्णः हसन्, भवान् इन्द्रः इति अहं जानामि। भवता मादृशाय वरः दातव्यः, न तु एवं याचना करणीया। यदि अहं भवते कवचं कुण्डलयुगलं च दास्यामि, तर्हि शत्रवः मां जेतुं शक्नुयुः। ततः मम अपख्यातिः स्यात्। अतः तस्मात् रक्षणार्थं भवान् मह्यं भवदीयां शक्तिं वा ददातु इति उक्तवान्। एतत् अङ्गीकुर्वन् इन्द्रः, अस्तु नाम, शक्तिं दास्यामि अहम्, किन्तु भवान् सकृत् एव तस्याः प्रयोगं कुर्यात्। एतद् भवता अनुमन्यते चेत् शक्तिं दास्यामि इति उक्तवान्। तदा कर्णः उक्तवान्, मम शत्रुः एकः एव, सः जितः चेत् अहं कृतकृत्यः भवेयम् इति। भवतः सः शत्रुः कः इति अहं जानामि। तया अर्जुनः संहरणीयः इति भवतः अपेक्षा, किन्तु यावत् कृष्णः तस्य सहायकः भवति तावत् भवान् तं जेतुं न शक्नोति। आस्तां तावत् सा कथा। अहं तु शक्तिं दास्यामि। प्राणापायपरिस्थितौ सर्वाणि अस्त्राणि यदा विफलानि भवन्ति तदा भवता मदीयशक्तेः उपयोगः करणीयः। अविचिन्त्य सामान्ये अवसरे तस्याः प्रयोगः क्रियते चेत् सा भवतः प्राणान् एव अपहरेत् इति सूचितवान् इन्द्रः। शरीराङ्गभूतस्य कवचस्य कुण्डलयोः च पृथक्करणसमये मम वेदना यथा न स्यात् तथा वरं ददातु इति प्रार्थितवान् कर्णः। इन्द्रः तत् अङ्गीकृतवान्। ततः इन्द्रतः शक्तिं प्राप्य कर्णः इन्द्राय स्वस्य कवचं कुण्डलयुगलं च दत्तवान्। एषा वार्ता सर्वत्र प्रसृता। एतां वार्तां श्रुत्वा पाण्डवाः सन्तुष्टाः जाताः। कौरवाः च विषादं प्राप्तवन्तः। पाण्डवाः यदा द्वैतवने वसन्तः आसन् तदा कश्चन ब्राह्मणः धावन् आगत्य, अहं मम आरणिं वृक्षशाखायां स्थापितवान् आसम्। कश्चन सारङ्गः वृक्षं स्वशरीरेण घर्षन् कण्डूतिम् आपनयन् आसीत्। तदा अरणिः तस्य शृङ्गे लग्नः। अनन्तरं सारङ्गः ततः पलायनम् अकरोत्। अरणिं विना मम अग्निकार्याणि न प्रचलन्ति। अतः कृपया अरणिम् अन्विष्य यच्छन्तु इति पाण्डवान् प्रार्थितवान्। पाण्डवाः झटिति सारङ्गम् अन्विष्यन्तः ततः गतवन्तः। सारङ्गः तैः दूरात् दृष्टः। सः निरन्तरम् अग्रे धावति स्म। पाण्डवाः अपि तं नैरन्तर्येण अनुसृतवन्तः। किञ्चित् कालानन्तरं सारङ्गः अरण्ये कुत्रापि अदृश्यः जातः। नैरन्तर्येण अनुसरणात् पाण्डवाः श्रान्ताः पिपासिताः च आसन्। शान्तिपरिहारार्थं ते कश्चित् वृक्षस्य अधः उपविष्टवन्तः। अस्माकं जीवने कष्टानि किमर्थम् आपतन्ति इति विषये तेषां चर्चा आरब्धा। एकैकः एकैकं कारणम् उक्तवान्। एतां चर्चाम् उपसंहर्तुम् इच्छन् धर्मराजः नकुलम् उद्दिश्य, सर्वेषां पिपासा अस्ति। वृक्षम् आरुह्य अनतिदूरे कुत्र जलम् अस्ति इति दृष्ट्वा तूणीरे जलम् आनयतु तावत् इति उक्तवान्। नकुलः वृक्षम् आरुह्य दर्शनात् ज्ञातवान् यत् अनतिदूरे एव सरोवरम् अस्ति इति। ततः सः अधः आगत्य सरोवरसमीपं गतवान्। यावत् सः सरोवरजलं स्वीकर्तुम् उद्युक्तः तावता कश्चन ध्वनिः श्रुतः। अलं जलस्पर्शेन मम प्रश्नानाम् उत्तरम् उक्त्वा जलं स्प्रष्टुम् अर्हति भवान्। एतत् सरोवरं मम अस्ति इति। नकुलः एतत् वचनम् उपेक्षमाणः जलं पातुम् उद्युक्तः। अतः सः तत्रैव मूर्छां गतः।
चिरकालानन्तरम् अपि नकुलः न प्रत्यागतः इत्यतः धर्मराजः सहदेवं प्रेषितवान्। सरोवरसमीपम् आगतः सहदेवः मूर्च्छां गतं नकुलं दृष्ट्वा आश्चर्यम् अनुभवन् अशरीरवाणीं श्रुत्वा अपि अपेक्षां प्रदर्शयन् यदा जलं स्पृष्टवान् तदा सः अपि मूर्च्छां गतः। अनन्तरं धर्मराजः वस्तुस्थितिं ज्ञात्वा आगच्छतु इति आदिश्य अर्जुनं प्रेषितवान्। अर्जुनः सरोवरतीरे मूर्च्छां गतौ सहोदरौ दृष्टवान्। एतस्य कारणीभूतः कः स्यात् इति चिन्तयन् सः परितः दृष्टिं प्रसारितवान्। पिपासाबाधाम् असहमानः सः यदा जलं पातुम् उद्युक्तः तदा यथापूर्वम् अशरीरवाणी श्रुता। यदि धैर्यं स्यात् तर्हि सम्मुखम् आगच्छतु तावत्। निलीय स्थित्वा कथनं किमर्थम् इति वदन् अर्जुनः यस्याः दिक्तः अशरीरवाणी श्रुता तस्यां दिशि बाणं प्रयुज्य जलं स्पृष्टवान्। तत्क्षणे एव सः अपि मूर्च्छां गतः। अनन्तरम् आगतः भीमः अपि अशरीरवाणीम् अपेक्षमाणः मूर्च्छां गतः। अन्ते धर्मराजः एव सरोवरसमीपम् आगतवान्। मूर्च्छां गतान् सहोदरान् दृष्ट्वा सः नितरां दुःखितः जातः। अत्रान्तरे अशरीरवाणी श्रुता। अहम् अस्मि बकः। एतस्मिन् सरोवरे स्थितान् मीनान् गृहीत्वा खादन् जीवामि अहम्। मम प्रश्नानाम् उत्तरम् अदत्त्वा एते भवतः सहोदराः जलं पातुम् उद्युक्ताः सन्तः एतां गतिं प्राप्तवन्तः सन्ति। भवान् वा मम प्रश्नानाम् उत्तरं दत्त्वा जलं पिबतु। मम वचनस्य अपेक्षा कृता चेत् भवतः अपि एतादृशी एव गतिः स्यात् इति। एतत् श्रुत्वा धर्मराजः सामान्यबकपक्षितः मरणं प्राप्तुम् अर्हाः न मम सहोदराः। अतः एतत्तु निश्चितं यत् भवान् बाकः तु न इति। वस्तुतः कः भवान्? किम् अपेक्ष्यते भवता? इति पृष्टवान्। आम्, अहं न बकः अपि तु यक्षराजः अस्मि इति वदन् यक्षः तालवृक्षाकारेण सरोवरतीरे दृष्टिगोचरः जातः। जलम् आवश्यकं चेत् मम प्रश्नानाम् उत्तरं दातव्यं भवता इति उक्तवान् च। पृच्छतु तावत् यथाशक्ति उत्तरं दास्यामि इति उक्तवान् धर्मराजः। यक्षः अनेकान् प्रश्नान् पृष्टवान्। धर्मराजः यथायोग्यम् उत्तरं दत्तवान्। एतस्य श्रवणात् यक्षः सन्तुष्टः। भवतः उत्तरस्य श्रवणात् सन्तुष्टः अस्मि। अतः एतेषु भवत्सहोदरेषु कञ्चित् उज्जीवयिष्यामि। कः उज्जीवनीयः मया इति पृष्टवान् यक्षः। यक्षराज नकुलम् उज्जीवयतु तावत् इति उक्तवान् धर्मराजः। महाबलशालिनि भीमे अपूर्वपराक्रमशालिनि अर्जुने च स्थिते अपि भवान् विमातृपुत्रं नकुलम् एव किमर्थम् उज्जीवयितुम् इच्छति इति पृष्टवान् यक्षः। मम पितुः कुन्ती माद्री चेति उभे पत्न्यौ। कुन्तीपुत्रेषु अहं जीवितः अस्मि। अतः माद्रीपुत्रयोः अपि कश्चन उज्जीवतु इति उद्देशेन अहम् नकुलस्य उज्जीवनं प्रार्थितवान् इति उक्तवान् धर्मराजः। धर्मद्रोहः न करणीयः इति भवान् चिन्तयति यत् ततः सन्तुष्टः अहं भवतः सहोदरान् सर्वान् अपि उज्जीवयिष्यामि इति उक्तवान् यक्षः। अनन्तरक्षणे एव भीमार्जुनौ नकुलसहदेवौ चापि निद्रातः इव लीलया उत्थितवन्तः। पिपासा बुभुक्षादयः तान् न बाधन्ते स्म। महात्मन्, एतस्य सर्वस्य दर्शनात् भासते यत् भवान् सामान्यः यक्षः न इति। वस्तुतः कः भवान् इति पृष्टवान् धर्मराजः। तदा यक्षः उक्तवान्, भवतः पिता धर्मदेवः एव अस्मि अहम्।
भवतः परीक्षार्थम् एव अहम् अत्र आगतः आसम् इति। आर्य कस्यचित् ब्राह्मणस्य अरणिः केनचित् सारङ्गेन नीतः। अरणेः अभावात् सः ब्राह्मणः अग्निकार्यादिकं कर्तुम् असमर्थः जातः अस्ति। तं सारङ्गम् अन्विष्यन्तः अत्र आगताः वयम्। अतः अरणिः ब्राह्मणेन यथा प्राप्येत तथा अनुगृह्णातु कृपया इति प्रार्थितवान् धर्मराजः। अहम् एव सारङ्गरूपं प्राप्य अरणिम् अपहृतवान्। भवताम् अत्र आनयनार्थम् अहं तथा कृतवान्। एषः स्वीक्रियतां ब्राह्मणस्य अरणिः। किमपि वरम् अपि प्रार्थयतु तावत् इति उक्तवान् धर्मदेवः। 12 वर्षात्मकः अस्माकं वनवासः समाप्तप्रायः अस्ति। अज्ञातवासकाले अस्मान् कोऽपि अभिज्ञातुं यथा न शक्नुयात् तथा वरेण अनुगृह्णातु इति प्रार्थितवान् धर्मराजः। तथास्तु इति उक्त्वा ततः अदृश्यः अभवत् धर्मदेवः। पाण्डवाः द्वैतवनं प्रत्यागत्य ब्राह्मणाय अरणिं दत्तवन्तः। अरणिप्राप्तितः सन्तुष्टः ब्राह्मणः पाण्डवान् आशीर्वादेन अनुगृह्य स्वस्थानं प्रति गतवान्। ततः अचिरात् एव पाण्डवानां वनवासावधिः समाप्तः। पाण्डवाः आत्मना सह वसतः ब्राह्मणान् उद्दिश्य ब्राह्मणोत्तमाः, इतः परम् अज्ञातवासः करणीयः अस्ति अस्माभिः, अतः आप्रच्छनम् इच्छामः वयम् इति वदन्तः ब्राह्मणान् प्रेषयन्तः अज्ञातवासः निर्विघ्नतया समाप्तः भवतु इति आशीर्वादं प्राप्तवन्तः। तदा धौम्यः पाण्डवान् उद्दिश्य अचिरात् एव भवतां कष्टानि अपगतानि भविष्यन्ति इति उक्तवान्। पाण्डवाः द्रौपद्या धौम्येन च सह आश्रमतः प्रस्थाय एकस्मिन् विजने स्थले वासं कृतवन्तः। श्वः आरभ्यणीयस्य अज्ञातवासस्य स्वरूपं कथं स्यात् इति विषये ते रहसि दीर्घचर्चां कृतवन्तः। अनुवर्तते।